ॐ श्री गुरुभ्यो नमः। हरिः ॐ। श्री आदित्य हृदय स्तोत्रम्। न्यासम्। अस्य श्री आदित्य हृदय स्तोत्र महामन्त्रस्य अहस्त्यो भगवान् ऋषिः। अनुष्टुप् छन्दः। श्री आदित्यात्मा सूर्यनारायणो देवता। सर्वत्र जय सिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। जयतु जयतु सूर्यं सप्तलोकैकदीपं किरणशमितपापं क्लेशदुःखस्य नाशम् अरुणकिरणगम्यम् आदिमादित्यमूर्तिं सकलभुवनवन्त्यं भास्करं तन्नमामि। अथ आदित्यहृदयम्। तदो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या प्रवीद्रामम् अहस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णु च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदः कालः यमः सोमो ह्यपाम्पतिः पितरो वसवत्साध्याः ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाः प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा खपस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरितश्वः सहस्रार्षिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भशिशिरः तपनो भास्करो रविः अग्निगर्भोऽतिदेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारकः घनवृष्टिरपामित्रः विन्ध्यभीतिप्लवङ्गमः आदपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्षश्वाय नमो नमः। नमो नमः सहस्रांशः आदित्याय नमो नमः। नम उग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नाय निदात्मने। प्रदक्षिणाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तं नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदैव सृजति प्रभुः। पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चित् नावसीदति राघव। पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणो महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यः जगाम च यथागतम्। एतच्छ्रुत्वा महातेजाः नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतः राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। क्रीडाशम्य सुशिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपाकमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रवीरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपदी संशयौ विदित्वा सुरगणमध्यगतो वचस्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य त्रष्टुमभ्यागतोरणम्। उपागम्य प्रवीध्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपे नित्यम् अक्षय्यं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येषः तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णु च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनतः कालः यमः सोमो ह्यपांपतिः। पितरो वसवः ह्यश्विनौ मरुतो मनुः। वायुर्वह्नि प्रजा प्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः। हरितश्वः सहस्रार्षिः सप्त सप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः तपन्नो भास्करो रविः। अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारगः घनवृष्टिरपामित्रः विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्षश्वाय नमो नमः। नमो नमः सहस्रांशः आदित्याय नमो नमः। नम उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वदे सर्वभक्षाय रौद्राय वपुषे नमः। समुघ्नाय हिमघ्नाय चतुर्घ्नायामिदात्मने हृदघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतं तदैव सृजतिः प्रभुः पायत्येष तपत्येषः वर्षत्येष खपस्थिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येनमापत्सु कृष्णेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव। पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम् एतत् त्रिगुणिदं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् शनो महाबाहो रावणं त्वौ वधिष्यसि। एवमुक्त्वा तदागस्त्यः जगाम च यथागतम्। एतच्छ्रुत्वा महातेजाः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुशिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपाकमत्। सर्वयत्नेन महता वधे तस्य धृतो भवत्। अथ रवीरवदनं निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपदिक्षंशयौ विदित्वा सुरगणमध्यगतो वचस्वरेति। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाक्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य प्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रविनाशनं। प्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम्। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको हेशः तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णु च शिवस्कन्दः प्रजापतिः। महेन्द्रो धनतः कालः यमः सोमो ह्यपाम्पतिः। पितरो वसवः साध्याः ह्यश्विनौ मरुतो मनुः। वायुर्वह्निः प्रजाः प्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः। हरितश्वः सहस्रार्षिः सप्त सप्त मरीचिमान्। तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः। अग्निगर्भोऽतिथेः पुत्रः शङ्गः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुस्सामपारकः। घनवृष्टिरपामित्रः विन्ध्यवीधिप्लवङ्गमः। मण्डली मृत्युर्विश्वो महातेजाः। नक्षत्रग्रह ताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायात्रये नमः। ज्योतिर्गणानां पदये दिनाधिपदये नमः। जयाय जयभद्राय हर्षयश्वाय नमो नमः। नमो नमः सहस्रांशः आदित्याय नमो नमः। नम उग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे। भास्वदे सर्वभक्ताय रौद्राय वपुषे नमः। तमुघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने। कृदघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे। नमस्ते रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदैव सृजति प्रभुः। पायत्येष तपत्येषः वर्षयत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चित् नावसीदति राघव। पूजयस्वैनमेकाग्रह देवदेवं जगत्पतिम्। एतत् त्रिगुणिदं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यः जगाम च यथागतम्। एतच्छ्रुत्वा महातेजाः नष्टशोको भवत्तदा। धारयामास सुप्रीतः राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तो परं हर्षमवाप्तवान्। त्रिराचम्य सुषिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमानः। निशिचरपदी संशयौ विदित्वा सुरगणमध्यगतो वचस्वरेति। सूर्यं सुन्दरलोकनाथममृतं वेदान्तसारं शिवं ज्ञानं ब्रह्ममयं सुरेशममलं लोकैकचित्तं स्वयं इन्द्रादित्यनराधिपं सुरगुरुं त्रैलोक्यचूडामणिं विष्णुं ब्रह्म शिवस्वरूपहृदयं वन्दे सदा भास्करं। भानो भास्करमार्ताण्ड चन्द्ररश्मे दिवाकर आयुरारोग्यमैश्वर्यं विद्या। इति श्रीमद्वाल्मीकि रामायणे युद्धकाण्डे सप्तोत्तरशततमं सर्गात्मकम् आदित्यहृदयस्तोत्रं सम्पूर्णम्।